ब्रह्मप्रीत्यर्थं पालवेलगोत्रोद्भवस्य माधव नामधेयस्य प्रसन्ना नामधेयवतिं महन्त नामधेयस्य ऐश्वर्या नामधेयवतिं सह कुटुम्बानां क्षेमस्थैर्यविजय अभया स्मृताः उक्षौ तदाग्राः सर्वे सप्तद्वीपावसुन्धरा ऋग्वेदो यजुर्वेदस्सामवेदो यधर्मणः तमनुदे प्रलयानस्वस्य वै प्राणः अमृतमावप्राणानेव यथा स्थानमवह्वयदे स्वामिन् सर्वजगन्नाथाय यावत् पूजावसानकम् तावत् प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु स्थिरो भव प्रदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु ध्यानं तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नादन्ति प्रचोदयात् महागणाधिपते नमः ध्यायामि ध्यानदुर्भयम् आवाहयामि आसनं समर्पयामि नवरत्नखचितस्मादरार्धायमाक्षरान् पादयोः पाद्यं दुर्भयमस्त्यर्घ्यं दुर्भयमघ्याजमं समर्पयामि महाकाली महालक्ष्मी महासरस्वती नमः ओं कल्लोल्लो लसितामितां जिलाहरि मध्ये विराजन्मणे विवेकल्पकवाटिका परिवृते कादम्बराच्युद्बले रत्नस्तंभसहस्रनिर्मित सभा मध्ये विमानोत्तमे चिन्तारत्नविनिर्मिते जननिते सिंहासनं भावये दुर्गे कात्यायनी देवी शाम्भवी शंकर प्रिये मया भक्त्या कृतां पूजां गृहाणत्वं सुरेश्वरी एणाङ्कानलभानमण्डल लसत्श्रीचक्रमध्यस्थितां बालार्कद्युतिभासुरां करतलैः पाशाङ्कुशौ बिभ्रतीं चापं बाणमभिप्रसन्नवदनां कौसुम्भवर्णां सुकां तां त्वां चन्द्रकलावतीं समग्रां चारुस्मितां भावये महाकाली महालक्ष्मी महासरस्वती देवताय नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि नवरत्नखचितस्मादनार्धं कृतां पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिकस्नानं महाकाली महालक्ष्मी महासरस्वती देवताय नमः औपचारिकस्नानं ओं आपोहिष्ठामयो भवः तान ऊर्जेददातन महेरणाजक्तदेजोपश्चिपदमोरसत्यभाजयते हनः उषधीरिव मातरः ओं यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यदाख्यातं तन्मे ब्रूहि पितामहः ब्रह्मोवाच अस्ति गुह्यतमं विप्रसर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तत्शृणुष्व महामुने प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति च अष्टमं नवमं सिद्धिधात्री च नवदुर्गाः प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निनादह्यमानस्य वित्रमध्ये च तोरणे इषमे दुर्गमे चैव भयार्ताः शरणं गताः मदेषां जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृतानूनां तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशे रक्षसे तां न संशयः प्रेतसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्रियगजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मीः पद्मावती रक्षेत् मामूर्ध्व्यवस्थिता मालाधरे ललाटे च भ्रुवो वृक्षेत शश्वने त्रिनेत्रा च भ्रुवोर्मध्ये जमघण्टा च नासिके शङ्खिने चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिने कपोलो कालिका रक्षेत् कर्णमोदेतु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तां रक्षति कौमारी कण्ठदेशे च चण्डिका वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवं शेढनुर्धरे नीलटी च केशांश्चैवोर्धकेशनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान्यस्थमेधांसि पार्वती तन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखे नखज्वालामभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे दक्षे तधस्तात् वैष्णवेत्था मनोबुद्धे लक्ष्मी मे धर्मधारिणी प्राणापानो तथा व्यानमुदा लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षचण्डिके पुत्रां रक्षेन्महालक्ष्मी भार्यां रक्षतु भैरवे पन्थानं सुपथा रक्षेन्मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मी विजया सर्वदा स्थिता रक्षाहीनं ते स्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी जयन्ते पापनाशिनी पदमेकं न गच्छेतु यदीच्छेत् धनात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभस्य विजयः सार्वकामिकः यं यं चिन्तयेदेतां तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्यते भूतवेत्मान् निर्भयो जायते मत्विसङ्ग्रामे पराजितः त्रैलोक्येद भवेत् पूजः कवचेनावृतस्मान् इदं तु देव्याः कवचं देवानां विदुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः
दैवी कला भवेत् तस्य त्रैलोकेषु पराजितः जीवेद्वर्षशतम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननम् तावत् तिष्ठति मेदिन्या सम्पदेः पुत्रपौत्रिके देहान्ते परमं स्थावयदुर्लभम् प्राप्नोति पुरुषो नित्यम् जगदम्बार्पणमस्तु ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह कामावह जातवेदो लक्ष्मीमनुपगामिनी यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानः अश्वभुक्तस्य फलानि तपदानुदन्तमाजां तराजाश्च बाह्या लक्ष्मीः उपैतु मां देवसगाक्षीर्तिर्गमणिनाथः प्रादर्भूतास्मि अभूतिमदमृत्तिं च तदवार्मिन्नुतमे गृहात् गन्धत्तारां दुरादर्यानुष्टपुष्टाङ्करीषणीम् ईश्वरीकुं सर्वभूतानां कामयो वह्वये श्रियं रामयिदं भवगर्जन इदं नादयने कुले मातरं वत्समालिनीम् आपस्रजन्तु रक्षानि चिक्रीतवदमे गृहे नित्यजयरीं मातरं श्रियं नादयने कुले आर्द्राम्बान्विन्देयं पुरुषाणः महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् कर्तमस्यैव दिक्लीदयिश्रुताः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीरेव देवता पद्मासने पद्मगुरु पद्माक्षे पद्मसम्भवे पुम्मां भजस्व पद्माख्ये येन सौख्यं लभाम्यः अष्टदाये च गोदाये धनदाये महाधने धनं मेऽर्जुदतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तस्याजाभिगोरदम् प्रजानां भवति माता आयुष्मन्तं करोतु मा चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेजसोमं पिबसोमं पिबत विपुलकटितटे पद्मवक्त्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीत्यम्दावद्महस्ता मम वसुगृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रराजतनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां पुरां श्रीमन्मन्दकराक्षिकरसजा वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीर्सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्न मम सर्वदा वराङ्कुतोपागमभेदमुद्रां करैर्वहन्तीङ्गमनादनस्थां बालार्ककोटूम् अपोहिष्ठामयो भुवः तान ऊर्जधातन हेरणाय जग्धसे चोपश्चिरतमोदहत्वस्य भाजयते हनः गतिरुदमात्रः स्मारङ्गमामभोजस्यक्षया यजिङ्गथा आपो जनयथा जनः